कामाक्षे येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मैजुषतां देवे सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत पुत्रिः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ते कृतपुण्यानां भक्त्या श्रीसूक्त जपेत् सदा वर्षन्तु ते विभावरे दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्य ब्रह्मद्विषोज्जये पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्नधस्ता।